श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्यस्यां मालिकायाम् अद्यतनश्लोकः अत्र वर्तते। अश्वत्थहुतभुग्वास गोविन्दस्य सदाश्रय अशेषं हर मे शोकं वृक्षराजनमोऽस्तु ते। एतस्य श्लोकस्य पदच्छेदः एवं भवेत्। अश्वत्थ हुतभुग्वास गोविन्दस्य सदाश्रय सदा आश्रय अशेषं हर मे शोकं वृक्षराज नमः अस्तु ते। सम्प्रति श्लोकस्य अन्वयं पश्यामः। अश्वत्थ हुतभुग्वास गोविन्दस्य सदाश्रय हे वृक्षराज ते नमः अस्तु मे शोकम् अशेषं हर। एतेन श्लोकेन वयम् अश्वत्थवृक्षस्य पुरतः स्थित्वा प्रार्थनां कुर्मः। अत्र अश्वत्थवृक्षस्य नाम अश्वत्थ। हे अश्वत्थ, हे हुतभुग्वास, नाम यत्किमपि वयं होमरूपेण दद्मः तत् यः स्वीकरोति सः हुतभुग् भवति, अग्निः भवति, अग्नेः वासः अत्र भवति। तादृशः गोविन्दस्य सदाश्रय, यः गोविन्दः भवति, भगवान् भवति, नारायणः भवति, तस्य आश्रयरूपेण वर्तते अश्वत्थवृक्षः। गोविन्दः सदापि अत्र आश्रयं प्राप्तवान् अस्ति। गोविन्दस्य आश्रयरूपेण अस्ति अयं वृक्षः। हे वृक्षराजा, वृक्षाणां राजा भवति एषः अश्वत्थवृक्षः। हे वृक्षराज ते नमः, तुभ्यं नमः, तुभ्यं प्रणामः अस्तु, मम प्रणामं स्वीकरोतु। मे मम शोकम् अशेषं हर, मम जीवने शोकरूपेण दुःखरूपेण यत्किमपि अस्ति तत्सर्वं भवान् स्वीकरोतु, हरतु अथवा नाशयतु। कथम्? अशेषरूपेण, यत्किमपि शेषरूपेण न तिष्ठेत् तथा सर्वं मम शोकं दुःखं पीडां च नाशयतु इति अश्वत्थवृक्षस्य पुरतः एनां प्रार्थनां वयं कुर्मः। अयं श्लोकः अनुष्टुप् छन्दसि विद्यते। एकवारं गातुं प्रयत्नं करवाम। अश्वत्थहुतभुग्वास गोविन्दस्य सदाश्रय अशेषं हर मे शोकं वृक्षराज नमोऽस्तु ते। एतस्य श्लोकस्य अभ्यासं कुर्वन्तु, कण्ठपाठं कुर्वन्तु। अग्रिमं श्लोकं स्वीकृत्य पुनः आगमिष्यामि। तावत्पर्यन्तं शुभमस्तु। धन्यवादः।